नमस्काराः बन्धवः। सिद्धान्तकौमुद्याः भवादिप्रकरण पाठे अद्य 50-अधिकशततमः पाठः प्रवर्तते। विगते पाठे स्खद स्खदने इति धातुपर्यन्तं रूपाणि उक्तानि। स्खदन शब्दस्य अर्थः अपि कृतः। स्खदनं नाम विद्रावणम्, कठिनस्य वस्तुनः द्रवीकरणम् अग्न्यादि तापबलेन। ततः अग्रे धातवः वक्तव्याः। अग्रे धातुरस्ति क्षजि गतिदानयोः। गतौ दाने च अर्थे अयं धातुरस्ति। अयं धातुः इदित् अस्ति। इदित्वात् धातोर्नुमागमो भवति। नकारस्य अनुस्वारे परसवर्णे क्षञ्ज इति धातुरूपं जायते। तस्मात् धातोः रूपाणि प्रथमं वक्तव्यानि। तदनन्तरं मित्सु अस्य धातोः पाठस्य सामर्थ्यं किम् इत्यपि वक्तव्यम्। प्रथमं रूपाणि वदन्तु। लटि क्षञ्जते, लिटि चक्षञ्जे, लुटि क्षञ्जिता, लृटि क्षञ्जिष्यते, लोटि क्षञ्जताम्, लङि अक्षञ्जत, विधिलिङि क्षञ्जेत, आशीर्लिङि क्षञ्जिशिष्ट, लुङि अक्षञ्जिष्ट, लृङि अक्षञ्जिष्यत। इदानीं प्रश्नः कर्तुं शक्यते यत् अयं धातुः इदित् अस्ति। इदित्वात् नुमागमो भवति। स च नुम् मित्वात् अन्त्यात् अचः, अन्त्यात् वर्णात् पूर्ववर्ती भवति। अन्त्यात् अचः परः, मिदचोन्त्यात् परः इति सूत्रेण अन्त्यात् अचः परः, अन्त्यात् वर्णः पूर्वभावी। एवं च क्षज इत्यस्य नुमि कृते किं रूपं जातं? क्षञ्ज। अत्र अन्त्यात् जकारात् पूर्वः वर्तते नकारः, स एव उपधासंज्ञकः। तस्य तु ह्रस्वः भवितुं नार्हति। मित्वस्य किं फलं? मितां ह्रस्वः इति उपधाया ह्रस्वः। किंच चिण्णमुलोर्दीर्घोन्नतरस्याम् इति चिण्परे णमुल्परे च णौ उपधायाः विकल्पेन दीर्घः। तत्फलं तु अत्र भवितुं नार्हति, यतो हि उपधायां नकारः अस्ति। तस्य न ह्रस्वो भवेत् नापि दीर्घो भवेत्। तर्हि अस्य धातोः मितां मध्ये पाठः किमर्थः इति प्रश्नः उपस्थितो भवति। तस्य प्रश्नस्य समाधानम् उक्तं ग्रन्थकृता। किं? मित्वसामर्थ्यात् अनुपधात्वेपि चिणनमुलोः इति दीर्घविकल्पः। ह्रस्वस्य तु प्राप्तिर्नास्ति, यतो हि उपधायाः नकारात् पूर्वम् अपि ह्रस्व एव वर्तते। तस्य प्रवृत्तौ अपि ह्रस्वस्य ह्रस्व एव भवति। अकारस्य अकार एव फलं दृश्यते दीर्घविधौ। उच्यते समाधानं। यद्यपि क्षञ्ज धातौ उपधायाम् अच् नास्ति, यस्य ह्रस्वो वा भवेत् दीर्घो वा भवेत्, तथापि यतो हि अयं धातुः मितां मध्ये पठितः, अतः मिन् मध्ये पाठसामर्थ्यात् यद्यपि उपधायां नास्ति अच्, तथापि उपधावर्ती यः नकारः तस्मात् प्राक् वर्तते अकारः, तस्यैव अकारस्य भविष्यति दीर्घविकल्पः। चिण्णमुलोर्
दीर्घोन्यतरस्याम इति सूत्रेण। अन्यथा मितां मध्ये अस्य पाठः व्यर्थः स्यात्, किन्तु अस्मिन् शास्त्रे किमपि व्यर्थं नास्ति। तर्हि मितां मध्ये अस्य धातोः पाठः कथं व्यर्थो भवेत्? तस्मात् पाठ सामर्थ्यात् इदं कल्प्यते यत् उपधायां यद्यपि नास्ति अच अकारः तथापि तस्य विकल्पेन दीर्घो भवत्येव। कुत्र? चिणपरे नौ परतः। अतः दीर्घे कृते क्षाञ्जं क्षाञ्जम् इति रूपं भवति। विकल्पेन अस्ति दीर्घः, दीर्घाभावे क्षञ्जं क्षञ्जम् इत्यपि रूपं भवति। एवं चिणपरे णौ परतः अक्षञ्जि अक्षाञ्जि इति द्विविधं रूपम्। नवलपरेणौ क्षञ्जं क्षञ्जं क्षाञ्जं क्षाञ्जम्, चिणपरेणौ अक्षञ्जि अक्षाञ्जि इति रूपाणि सिद्ध्यन्ति। तदेव उक्तं मित्तु सामर्थ्यात् अनुपधात्वेपि उपधायां अचि असति अपि चिण्णमुलोः इति दीर्घ विकल्पः भवत्येव। उपधायाः प्रागवर्ती यः अकारः तस्य विकल्पेन दीर्घो भवति। अतः अक्षञ्जि अक्षाञ्जि इति चिणपरे अणौ द्विविधं रूपं, क्षञ्जं क्षञ्जं क्षाञ्जं क्षाञ्जम् इति णमुल्परे अणौ द्विविधं रूपम्। अग्रे दक्ष गति हिंसनयोः गतौ अर्थे हिंसायां च अर्थे दक्ष धातुः वर्तते। लोके दक्ष शब्दस्य अर्थो भवति प्रवीणः। अयम् अस्यां कलायां दक्षः प्रवीणः निपुणः। महिम्नः स्तोत्रे यत् पद्यम् अस्ति तत् स्मर्यते। दक्ष शब्दस्य प्रयोगः अस्ति क्रिया दक्षो दक्षः क्रतुपतिरधीशस्तनुभृतां ऋषीणामार्त्वेज्यं शरणद सदस्या सुरगणा क्रतुभ्रंशस्त्वत्त क्रतुफलविधा न व्यसनिनो ध्रुवं कर्तु श्रद्धा विधुरमभिचाराय हि मखा। मखाः यज्ञः यज्ञादीनि पुण्यकर्माणि यत्र श्रद्धा भवति तान्येव कर्माणि सफलानि भवन्ति। यत्र श्रद्धायाः विरहो भवति तानि सफलानि न भवन्ति। यथा दक्षस्य यः राजा आसीत्, यश्च निपुणः आसीत् सर्वासु क्रियासु, क्रिया दक्षो दक्ष स आसीत् यज्ञकर्ता क्रतुपति अधिशस्तनुभृतां शरीरधारिणाम् अधिपः राजा। अत्र दक्ष धातुः वर्तते गतौ अर्थे हिंसायां च अर्थे। धातवः अनेकार्थाः भवन्ति। योऽयं वृद्धिशैघ्र्ययोः अनुदात्तेत्सु पठितः तस्य इह अर्थविशेषे मित्वार्थोऽनुवादः। अत्र यः धातुः उच्यते दक्ष धातुः स वस्तुतः अनुवाद रूपः। पूर्वं यः उक्तः उदितः तस्यैव पुनर्वदनं भवति अनुवादः। अनुपश्चात् वदनम् अनुवादः उक्तस्य कथनं। तो अयं धातुः पूर्वम् उक्तः। कस्मिन् अर्थे उक्तः? वृद्धौ अर्थे
शीघ्रिये च अर्थे शीघ्रतायाम् तयोयं दक्ष धातुः वृद्धि शीघ्र्ययोः अनुदात्तेत्सु पठितः तत्रापि अयं धातुः अनुदात्तेत् वर्तते अर्थात आत्मनेपदी वर्तते अत्रापि अनुदात्तेत् अस्ति आत्मनेपदी अस्ति तस्यैव इह अनुवादः किमर्थम् किमर्थम् अयम् अनुवादः अयं पृथगेव धातुः कस्मात् न मन्यते य उच्यते अर्थ विशेषे मित्वार्थः अत्र यः उक्तः अर्थः गतिः हिंसनं च तयोः अर्थयोः मित् यथा स्यात् अयं धातुः तदर्थम् अत्र स एव धातुः अनुदितः न तु अपूर्वोऽयं धातुः धात्वन्तरं नास्ति यह धातुः पूर्वम् उक्तः वृद्धौ शीघ्रिये च अर्थे स एव धातुः मित्व कार्य विधानार्थम् अत्र अनुदितः अतः दक्ष धातोः गतौ अर्थे हिंसायां च अर्थे मित्वसत्वात् तत्प्रयुक्तं कार्यं भवति चिन्नमुलोर् दीर्घोऽन्यतरस्याम् इति विकल्पेन दीर्घः अत्रापि मित्व सामर्थ्यात् अनुपधात्वेपि दीर्घो भवति दक्ष इत्यत्रापि उपधा नास्ति अकारः उपधायां तु ककारः वर्तते कष वर्णयोः योगेन क्ष इति रूपं जायते अन्त्यः षकारः तत्पूर्ववर्ती ककारः अस्ति उपधा तस्य तु दीर्घादेशो भवितुं न शक्नोति अतः मित्व सामर्थ्यात् तस्मात् पूर्ववर्ती यः अकारः तस्यैव भवति मित्व कार्यं विकल्पेन दीर्घः अतः णमुल परे णौ विकल्पेन दीर्घे दक्षं दक्षं दाक्षं दाक्षम् इति रूपाणि भवन्ति चिण् परे च णौ दीर्घ विकल्पेन अदक्षि अदाक्षि इति रूपद्वयं सिद्ध्यति लकारेषु अस्य प्रयोगाः लटि दक्षते लिटि ददक्षे लुटि दक्षिता लिटि दक्षिष्यते लोटि दक्षताम् लङि अदक्षत विधिलिङि दक्षेत आशीर्लिङि दक्षिशिष्ट लुङि अदक्षिष्ट दृङि अदक्षिष्यत अग्रे धातुरस्ति कृप कृपायां गतौ कृपा इति पृथक् अर्थः वर्तते गतिः पृथक् अर्थो वर्तते अर्थद्वयमस्ति कृपायाम् अर्थे गतौ च अर्थे कृप धातुः अस्ति अस्य रूपाणि कृपते चक्रपे कृपिता कृपिष्यते कृपताम् अक्रपत कृपेत कृपिशिष्ट अक्रपिष्ट अक्रपिष्यत अग्रे कदि क्रदि क्लदि वैक्लव्ये विकलतायाम् अर्थे एते त्रयः धातवः सन्ति त्रयोपि इदितः सन्ति इदित्वात् नुमि नकारस्य अनुस्वारे परसवर्णे नकारादेशो भवति अतः धातवो भवन्ति कन्द क्रन्द क्लन्द एतेषां त्रयाणां सहैव रूपाणि वक्तव्यानि लटि कन्दते क्रन्दते क्लन्दते लिटि चकन्दे चक्रन्दे चक्लन्दे लुटि कंदिता क्रंदिता क्लंदिता लृटि कंदिष्यते क्रंदिष्यते क्लंदिष्यते लोटि कंदताम क्रंदताम क्लंदताम लङि अकंदत अक्रंदत अक्लंदत विधिलिङि कंदेत क्रंदेत क्लंदेत आशीर्लिङि क्रंदिशिष्ट कंदिशिष्ट क्रंदिशिष्ट क्लंदिशिष्ट लुङि अकंदिष्ट अक्रंदिष्ट अक्लंदिष्ट लिङि अकंदिष्यत अक्रंदिष्यत अक्लंदिष्यत वैकल्ये इति एके केचन व्याख्याकाराः वदन्ति यत् वैक्लव्ये इत्यस्य स्थाने वैकल्ये इति पाठः अस्ति वैकल्यं नाम विकलता तत्रापि अस्ति त्रयोपि अनिदितः इति नन्दी
आचार्यः नन्दी वदति एते त्रयोपि धातवः इदितः न सन्ति अपितु अनिदितः एव सन्ति। इदित्वा भावात् नुमागमो न भवति। ततः कदते क्रदते क्लदते इत्येवं विधानि रूपाणि भवन्ति। इदितः इति स्वामी आचार्यः स्वामी वदति नहीं एते त्रयः अपि इदितः सन्ति अतः यानि रूपाणि उक्तानि तानि एव भवन्ति। कदि क्रदि इदितौ आचार्यस्य मैत्रेयस्य मतं वर्तते अत्र द्वौ धातु कदिः क्रदिश्च एते स्तः इदितौ अतः इदित्वात् नुम् भवति कदि धातोः कन्दते क्रदि धातोः क्रन्दते इति रूपं भवति। क्रद क्लद इति च अनिदितौ अग्रे द्वौ धातु अनिदितौ अपि स्तः तौ कौ एकः क्रद धातुः अपरः क्लद धातुः अतः अनयोः क्रदते क्लदते इत्यादीनि रूपाणि भवन्ति। अतः आचार्यस्य मैत्रेयस्य मतेन चत्वारः धातवः जाताः कदि क्रदि इदितौ क्रद क्लद इति अनिदितौ। क्रदि क्रदि क्लदीनाम् आह्वानरोदनयोः परस्मैपदिषु उक्तानां पुनरिह पाठो मित्वार्थः आत्मने पदार्थश्च। एते त्रयोपि धातवः कदिः क्रदिः क्लदिश्च पूर्वं परस्मैपदिषु पठिताः तत्र परस्मैपदिनः सन्ति। आह्वाने अर्थे रोदने च अर्थे कन्दति क्रन्दति क्लन्दति इत्येवं विधानि रूपाणि भवन्ति पूर्वम् उक्ताः एते धातवः। तेषाम् एव धातूनाम् अत्र पुनः पाठः वर्तते। अत्र पाठस्य फलं द्वयम् एकं मित्संज्ञा मित्तुफलम् अकारस्य विकल्पेन दीर्घः अपरम् आत्मनेपदं च तत्र परस्मैपदिषु पठिताः सन्ति अतः परस्मैपदिनः सन्ति कन्दति क्रन्दति क्लन्दति अत्र आत्मनेपदिषु पठिताः अनुदात्तेतः अतः कन्दते क्रन्दते क्लन्दते इत्येवं विधानि रूपाणि भवन्ति। अतः एतेषां त्रयाणां धातूनां पाठस्य अत्र घटादिगणे फलद्वयम् एकं घटादयो मितः इति मित्वार्थम् अपरम् आत्मने पदार्थं च। अग्रे हि त्वरा संभ्रमे इति धातुः वर्तते तत्र हि इत्यपि इत् अन्त्यः आकारः अपि इत् रेफान्तः त्वर धातुः अस्ति तस्य रूपाणि त्वरते लिटि तत्त्वरे लुटि त्वरिता लृटि त्वरिष्यते लोटि त्वरतां लङि अत्वरता विधिलिङि त्वरेता आशीर्लिङि त्वरिशिष्टः लुङि अत्वरिष्टः लृङि अत्वरिष्यतः। शित्वात् अंग भवति शित् विदाति भ्योङ् इति शित्वस्य फलं पूर्वम् उक्तं तस्मात् त्वर धातोः अङि टापि त्वरा इति रूपं जायते। यथा घट धातोः घटा व्यथ धातोः व्यथा प्रथ धातोः प्रथा तथैव त्वर धातोः त्वरा इति रूपं जायते। गणसूत्रमस्ति घटादयः शितः घटादयः ये धातवः उक्ताः ते शितः सन्ति शित् संज्ञकाः सन्ति। सर्वत्र इतः शकारस्य अनुयोगो नास्ति एकत्रैव उच्यते एते धातवः शितः सन्ति अतः शित्वफलं किं शित् विदाति भ्योङ् इति अंग प्रत्ययः शित्वात् अंग कृत्सु वक्ष्यते अंग प्रत्ययः कृत् अस्ति अतः कृदन्त प्रकरणे आगमिष्यति त्वरा इति रूपं सिद्ध्यति। एवं च त्वरत्यन्ताः ये धातवः उक्ताः आत्मनेपदिनः घटचेष्टायाम् इत्यारभ्य त्रयोदश ते त्रयोदश धातवः सम्पूर्णाः अस्ति। समयः अग्रेपि पाठः चालनीयः भवतु। अथ फणान्ताः परस्मैपदिनः
अग्रे ज्वर रोगे इति धातुम आरभ्य फण धातु पर्यंतम ये धातवः सन्ति ते परस्मैपदिनः सन्ति आत्मनेपद निमित्तहीनाः उभयपद निमित्तहीनाः सन्ति अतः परस्मैपदिनो भवन्ति एते न अनुदात्तेतः न ङितः न स्वरितेतः नापि ङितः अतः शेषात् कर्तरि परस्मैपदम् इत्यनेन परस्मैपदं भवति तत्र प्रथमो धातुः वर्तते ज्वर रोगे रोगे अर्थे ज्वर धातु ज्वरः भवति तापः शरीर तापमानस्य वृद्धेः रूपाणि लटि ज्वरति लिटि जज्वर जज्वरतुः जज्वरुः लुटि ज्वरिता लिटि ज्वरिष्यति लोटि ज्वरतु लङि अज्वरत् विधिलिङि ज्वरेत् आशीर्लिङि ज्वर्यात् लुङि बदब्रज हलन्तस्याचः इत्यनेन प्राप्तायाः वृद्धेः नेति इति निषेधे अतो हलादेर्लघोः इति विकल्पेन वृद्धौ प्राप्तायां तां विकल्प वृद्धिं बाधित्वा अतोल रान्तस्य इत्यनेन नित्यं वृद्धिर्भवति अत्र वर्तते अकार समीप वर्ती रेफः ज्वर इत्यत्र वकारोत्तरम् अकारः अस्ति तत्समीपवर्ती रेफः वर्तते तदन्तम् अङ्गं ज्वर धातुः अस्ति अतः तस्य सिचिपरतः वृद्धिः नित्यैव भवति अतः अज्वारी इति एकं रूपम् लिङि अज्वरिष्यात् अग्रे अस्ति गड सेचने सेचने अर्थे गड धातुः रूपाणि गडति जगाड जगडतुः जगडुः गडिता गडिष्यति गडतु अगडत् गडेत् गड्यात् अगडीत् अगाडीत् अत्र विकल्पेन वृद्धिः अतो हलादेर्लघो इत्यनेन लिङि अगडिष्यात् अग्रे अस्ति हेड वेष्टने वेष्टने अर्थे धातुरस्ति हेड डकारान्तः रूपाणि हेडति जिहेडा जिहेडतु जिहेडुः हेडिता हेडिष्यति हेडतु अहेडत् हेडेत् हेड्यात् अहेडीत् अहेडिष्यत् हेड्रि अनादरे इति आत्मनेपदिषु गतः आत्मनेपदेषु ऋदित् धातुः अस्ति हेड्रि अनादरे स एव उत्सृष्टानुबन्धः अनूद्यते अर्थ विशेषे मित्वार्थम् स एव धातुः अयमपि अस्ति तत्र ऋकारः अनुबन्धः अस्ति अत्र ऋकारः अनुबन्धः नास्ति उत्सृष्टानुबन्धः उत्सृष्टः अनुबन्धः यस्य उत्सृष्टः परित्यक्तः तर्हि स एव धातुः किमर्थम् अत्र अनुद्यते उच्यते अर्थ विशेषे मित्वार्थम् वेष्टने अर्थे मित् भवति मित्वस्य फलं मितां ह्रस्वः इति उपधायाः एकारस्य ह्रस्वः एकारस्य ह्रस्वः इकारो भवति अतः णिचि परे हेड वेष्टने इति धातोः रूपं भवति हिडयति अनादरे अर्थे यः गतः तस्य णिचि रूपं भवति निजन्तस्य हेडयति वेष्टने हिडयति अनादरे हेडयति इति रूपभेदः परस्मैपदिभ्यो जुरादिभ्यः प्रागेवानुवादे कर्तव्ये परस्मैपदिनः ये धातवः सन्ति ज्वररोगे इत्यादयः एतेभ्यः धातुभ्यः जुरादिभ्यः पूर्वमेव अस्य अनुवादः कुतो न कृतः यतो हि हेड्रि अनादरे इत्यपि आत्मनेपदी स एव आत्मनेपदी अत्रापि भवेत् यदि ज्वररोगे इत्यस्मात् प्रागेव उच्येत तर्हि ज्वररोगे इत्यादिषु अस्य पाठः किमर्थं कृतः उच्यते तन्मध्ये अनुवाद सामर्थ्यात् परस्मैपदं ज्वरादिषु अस्य अनुवादः कृतः अतः ज्वरादिषु अनुवाद सामर्थ्यात् अयं धातुः अत्र परस्मैपदी अस्ति तत्र
अनादरे अर्थे आत्मनेपदी अस्ति। अभेष्टने अर्थे यतो हि अयं परस्मैपदीषु धातुषु पठितः अतः परस्मैपदी भवति। अतः रूपमुक्तं लटि हेडति लिटि जिहेड हिडयति मित्वस्य फलं निचि परे एकारस्य ह्रस्वः इकारः किंच अहिडि अहीडि किं परेणौ परतः इकारस्य प्रथमं मितां ह्रस्वः इति एकारस्य ह्रस्वः इकारः तदनन्तरं ह्रस्वस्य इकारस्य चिण्णमुलोर् दीर्घो नितरस्याम् इति विकल्पेन दीर्घः दीर्घे कृते अहीडि दीर्घाभावे अहिडि इति रूपं भवति। अनादरे तु हेडयति इत्येव भवतु। अत्र भवतु पाठविरामः। ओम शांति शांति शांति।